ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्वस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववदयत्पुरुषः पादोऽस्येह भवात्मनः ततो विश्वङ्ग्यक्रामतो शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिष्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रेस्म यद्मस्य रद्धभिः सप्तास्यासन् परिधयः त्रिस्सप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं वरीषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः वृषः सामानि जज्ञिरे चन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभया दतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन्नो मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः दशणम् ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रो अजाह्यतां चन्द्रमा मनसो जातः चक्षुः सूर्यो अजाह्यतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्नु यदास्ते धाता प्रस्ताध्यमुदा जहारां चक्रप्रविद्वान् परिचश्च तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रेश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिन्व्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ तच्चैयोरा वृणीमहे गातुं यज्ञायां गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं चिन्नो अस्त्वद्विपदे चञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः।